स्नेहं विजह्यां तव हि करुणया त्वयि उपावेशितात्मा सर्वं त्यक्त्वा चरेयं सकलमपि जगद्वीक्षमाया विलासं नानाद्वाद्भ्रान्तिजन्यात् सति खलु गुणदोषावबोधे विधिर्वा व्यासेधो वा कथं तौ त्वयि निहितमतेः वीतवैषम्यबुद्धेः क्षुतृष्णालोपमात्रे सददकृदधियो जन्दवस्यन्त्यनन्ताः तेभ्यो विज्ञानवत्वात् पुरुष इह वरः सज्जने दुर्लभैव तत्राप्यात्मात्मनः स्यात् सुहृदपि च रिपुः यस्त्वयि न्यस्तचेताः तापोचित्तेरुपायं स्मरति स हि सुहृत् स्वात्मवैरी ततोऽन्यः त्वत्कारुण्ये प्रवृत्ते कैव न हि गुरुः लोकवृत्ते बिभूमन् सर्वाक्रान्तापि भूमिः न हि चलति ततः सक्षमां शिक्षयेयं गृह्णीयामीश तत्तद्विषयपरिचयेऽप्यप्रसक्तिं समीराद् व्याप्तत्वञ्चात्मनो मे गगनगुरुवशाद् भातु निर्लेपता च स्वच्छस्यां पावनोऽहं मधुर उदगवत् वह्निवन्मास्म गृह्णां सर्वाणीनोऽपि दोषं तरुषतमिव मां सर्वभूतेष्वेया पुष्टिर्नष्टिकलानां शशिन इव तनोः आत्मनोऽस्तीति विद्यां तोया दिव्यस्तमार्ताण्डवदपि च तनुष्वेकतां त्वत्प्रसादात् स्नेहाद्यादास्तपुत्र प्रणयमृतकपोदायितो मा स्वभुवं प्राप्तं प्राश्नन् सहेय क्षुदमपि शयुवत् सिन्धुवत् श्यामगाधः मापप्तं योषितादौ शिगिनिशलभवत् भृङ्गवत् सारभागी भूयासं किन्तु तद्वद्धनचयनवशाद् माहमेष प्रणेशं मा बध्यासं तरुण्या गज इव वशया नार्जयेयं धनौघं हत्तान्यस्तं हि माध्वीहर इव मृगवत् मामुहं ग्राम्यगीतैः नात्यासज्जेय भोज्ये जश इव बडिहे पिङ्गलावन्निराशः सुप्यां भक्तव्ययोगात् कुरर इव विभो सामिषोऽन्यैर्न हन्यै वर्तेय त्यक्तमानः सुखमतिशिशुवत् निस्सहायश्चरेयं कन्याया एकशेषो वलय इव विभो वर्जितान्योन्यघोषः त्वच्चित्तो नावबुद्धि परमिषु कृदिव क्ष्माभृदायानघोषं गेहेष्वन्यप्रणीतेषु अहिरिव निवसान्युन्दुरोर्मन्दिरेषु त्वय्येव त्वत्कृतं त्वं क्षपयसि जगदित्युर्ननाभात् प्रतीया त्वच्चिन्ता त्वत्स्वरूपं कुरुत इति दृढं शिक्षये पेशकारात् विड्भस्मात्मा च देहो भवति गुरुवरो यो विवेकं विरक्तिं दत्ते सञ्चिन्त्यमानो मम तु बहुरुजा पीडितोऽयं विशेषात् हि मे देहमोहं त्यज पवनपुराधीश यत्प्रेमहेतोः
गेहे वित्ते कलत्रादिषु च विवशिताः त्वत्पदं विस्मरन्ति सोऽयं वन्येषु नो वा परमिह परदः साम्प्रतं साक्षिकर्णत्वज्जिह्वाद्या विकर्षन्त्यवशमदैदत् कोऽपि न त्वत्पदाब्जे दुर्वारो देहमोहो यदि पुनरधुना दर्हि निःशेषरोगान् कृत्वा भक्तिं दृढिष्टां कुरु तव पदपङ्केरुहे पङ्कजाक्ष नूनं नानाभवान्ते समधिगतमिमं मुक्तिदं विप्रदेहं क्षुद्रेहाहन्त मामाक्षिप विषयरसे पाहि मां मारुतेश सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।